Sir, we can do YouTube live. हाँ, यूट्यूब लाइव। श्री सरस्वत्यै नमः। पुनः एकवारं स्वागतं सर्वेषाम्। अयादि प्रकरणं वयं श्रूयते खलु? आम्। अयादि प्रकरणम् अस्माभिः पठ्यते अधुना। शेयर करोमि स्लाइड। यचो यवः यावः इति सूत्रमस्ति। सूत्रे एचः इति षष्ठ्यन्तं पदं वर्तते। अय अव् आय आव् इति कृत्वा सर्वं मिलित्वा अयावा यावः इति आदेशः। सः प्रथमा विभक्त्यन्तम्। इदं सर्वं मिलित्वा गतसूत्रे अचि इति पदम् अस्माभिः पठितम् आसीत्। तस्य अनुवर्तनम् अस्मिन् अपि सूत्रे भवति। पश्यामः तस्य अर्थः कथं कृतः। एचः क्रमात् अय अव् आय आव् एते स्युः। एते आदेशाः स्युः। कदा ते आदेशाः भवन्ति? निमित्तं किम् इति चेत् पुनः अनुवृत्तिः भवति अचि। अचि परे सति नाम यदा स्वरः अग्रे वर्तते। कस्य अग्रे? एचः अग्रे। एच् इति शब्देन प्रत्याहारेण के वर्णाः स्वीक्रियन्ते इति प्रश्नः। एच् इति कथनेन के प्रत्यया अथवा के वर्णाः स्वीक्रियन्ते अस्माभिः? ए औ ऐ औ ए ओ ऐ औ इति चत्वारः। ऐ औ करेक्ट्। चत्वारः ए ओ ऐ औ इति। तेषां स्थाने, तेषां चतुर्णां स्थाने अपि क्रमात् ऐ औ आय आव् एते स्युः। कदा? निमित्तमस्ति अचि। अस्तु, सूत्रं तु स्पष्टम् अभूत्, यतोहि वरदराजाचार्येण वृत्तिः लिखिता। अन्यथा किञ्चित् क्षम्यतां, पुनः उच्यताम्। वयं इदं यान्तावान्तादेश हाँ, वदतु वदतु। आम्ही याला यान्तावान्त यान्तवान्तसन्धि। कदाचित् अयादि आदेशः अपि उच्यते, कदाचित् यान्त वान्त इति उच्यते। किमर्थं यान्तवान्त इति चेत् ऐ इत्यत्र यकार अन्ते वर्तते, अव् इत्यत्र वकार अन्ते विद्यते चेत् यान्त वान्त सन्धि इति अपि अनेन नाम्ना अयं सन्धिप्रकारः ज्ञायते। यान्तवान्तसन्धि। यस्य अन्ते यकारः यस्य अन्ते वकारः सः आदेशरूपेण विधीयते इति कृत्वा यान्तवान्तसन्धि। अस्तु, कस्य स्थाने? एचः स्थाने भवति। अधुना प्रश्नः। अस्माकं सविधे स्थानिनः के सन्ति? ए ऐ ओ औ इति किञ्चित् एवं स्थापयामि। ए ऐ ओ औ अथवा ए ओ ऐ औ एवमपि वक्तुं शक्यते। ते स्थानिनः सन्ति यत्र आदेशरूपेण ऐ औ आय आव् एते भवन्ति। अधुना एकारस्य स्थानं किम्? कंठ एकारस्य स्थानं किम् अस्ति? न वक्तुं शक्नोमि। न, तथा न स्थानमिति न स्थानं नाम इचु येषाणां तालु ऋटुरसाणां मूर्धा तत्र एव एका पङ्क्ति वर्तते। कण्ठतालुः। इचु येषाणां तालु इति उक्तमासीत्। मुखस्य स्थानं एतयोः कण्ठतालुः। कण्ठतालु। ओकारस्य तथा औकारस्य स्थानं किम्? ओदौ कण्ठोष्ठम्। कंठोष्ठ नाम एकारस्य अस्ति कण्ठतालु, ऐ इत्यस्य अपि अस्ति कण्ठतालु, ओ इत्यस्य कण्ठोष्ठम्,
औ इत्यस्यापि कण्ठोष्ठम्। अधुना समस्या इति अस्ति, यदि एकारस्य स्थाने आदेशः कर्तव्यः चेत् सः आदेशः कण्ठतालुवत् स्यात्। यस्य स्थानं कण्ठतालु अस्ति सः आदेशरूपेण कर्तव्यः। उदाहरणं चिन्तयामः। अत्र हरये इति पदम् अस्ति। हरये तत्र वस्तुतः चतुर्थीविभक्त्यन्तं साधनीयं वर्तते। चतुर्थीविभक्त्यन्तं पदं कथं भवति तत् वयं सुबन्तप्रकरणे पठिष्यामः एव। किन्तु यदि अहम् अधुना वदामि चेत् कदाचित् तत्र क्लिष्टता स्यात्। साक्षात् रूपं प्रति गच्छामि। हरे प्लस् ए इति लिखन्तु। हरे प्लस् ए। अस्तु, हरे इति एकमस्ति, ए इति अपरम्। अधुना किम् अस्ति? हरे इत्यत्र एकारः अस्ति। एकारः अस्ति तत्र निमित्तं किम्? अचि इति उक्तम्। अचि नाम कश्चन स्वरः, कोऽपि स्वरः तत्र भवितुम् अर्हति अच् प्रत्याहारस्थः। अत्र तु साक्षात् एकारः अस्ति, तत्र अच्त्वम् अस्ति। कस्य स्थाने आदेशः कर्तव्यः? ए इत्यस्य स्थाने। एकारस्य स्थानं किं? कण्ठतालु। अधुना आदेशः तु चत्वारः वर्तन्ते। आदेशाः चत्वारः। ऐ औ आय् औ। ऐ इत्यत्र अकारस्य कण्ठस्थानम् अस्ति, यकारस्य तालु अस्ति, नाम कण्ठतालुवाला ऐ इति प्रथमः अस्ति। औ नास्ति। औ इत्यत्र तु कण्ठ ओष्ठं वर्तते, औ त्यजामः। आय् इत्यत्र अपि आ इत्यस्य कण्ठस्थानम् अस्ति, यकारस्य तालुस्थानम् अस्ति। अधुना पुनः समस्या आपतिता। समस्या क्या? ऐ इत्यस्यापि कण्ठतालुस्थानम्, आय् इत्यस्यापि कण्ठतालुस्थानं चेत् ऐ कर्तव्यः एकारस्य स्थाने, उत आय् इति आदेशः कर्तव्यः इति प्रश्नः आयाति। स्थानेन्तरतमपि तत्र कार्यं न कर्तुं शक्नोति। कुतः? यतोहि स्थानं तु समानमेव उभयोः। तस्य कृते पुनः नूतनं सूत्रम् आयाति, परिभाषासूत्रम्। अनियमे नियमकारिणी परिभाषा। अव्यवस्थायां व्यवस्थाजनकम् अथवा व्यवस्था आपादकं सूत्रं परिभाषासूत्रम्। अधुना अत्र अव्यवस्था आसीत्। एकारस्य स्थाने अय कर्तव्यः उत आय कर्तव्यः इति समस्या आसीत्। अधुना सूत्रं वर्तते, यथासङ्ख्यम् अनुदेशः समानाम्। तस्य अर्थः समसम्बन्धी विधिः यथासङ्ख्यं स्यात्। अस्य अर्थः कः? यदा यदा स्थानिनः तथा आदेशाः समसम्बन्धः तत्र वर्तते, नाम यदि तयोः अथवा तेषां सर्वेषां संख्या समाना वर्तते। एच् इत्यत्र चत्वारः स्थानिनः, ए ओ ऐ औ इति चत्वारः स्थानिनः वर्तन्ते। तेषां स्थाने आदेशरूपेण विहिताः चत्वारः, ऐ औ आय् औ। यदा स्थानिनः संख्या तथा आदेशानां संख्या यदि समाना चेत् तत्र क्रमेण आदेशाः कर्तव्याः। नाम किम्? एकारस्य स्थाने ऐ, ओकारस्य स्थाने ओ औ, ऐकारस्य स्थाने आय् तथा औ इत्यस्य स्थाने आव्। इदम् एव बोध्यते अनेन सूत्रेण। अयं विषयः अनेन सूत्रेण प्रतिपादितः। सरलः एव अस्ति। यदा यदा स्थानेन्तरतमः कार्यं न करोति, यदा यदा सूत्रे स्थानिनः तथा आदेशः समानाः भवन्ति, नाम तेषां संख्या समाना भवति, तदा तदा अनेन सूत्रेण कार्यं कर्तव्यम् इति अर्थः। अस्तु, अधुना हरे प्लस् ए इति आसीत्, तस्य स्थाने ऐ इति आदेशः क्रियते चेत् हरये इति रूपं साध्यते।
अयमेव विषयम् अहं स्लैड् द्वारा अपि दर्शयामि। ततः अग्रिमं सूत्रमस्ति वान्तोयि प्रत्यये। तद्विषये अहं किञ्चित् अनन्तरं बोधयामि। अधुना स्लैड् द्वारा सः विषयः बोधयामि। गतकक्षायाम् अयं विषयः चर्चितः आसीत्। यदा यदा सूत्रे षष्ठी भवति सः स्थानीरूपेण तत्र स्थाप्यते। पश्यन्तु अधुना सूत्रं किम् इति चेत् एचो यवायावः इति सूत्रम्। सूत्रे एचः इति षष्ठ्यन्तं पदम्। एचः नाम किम्? ए ओ ऐ औ। अस्तु। अय अव आय आवः इति प्रथमा विभक्त्यन्तं पदम्। अय औ आय आवः इति नाम किं? प्रथमा विभक्त्या किं बोध्यते? विधीयमानाः आदेशाः बोध्यन्ते। कुत्र क्रियन्ते एते आदेशाः? उच्यन्ते अत्र एचः स्थाने। निमित्तं किम् अस्ति चेत् उच्यते अचि। सूत्रे तु साक्षात् अचिपदं नास्ति, किन्तु अनुवृत्त्या स्वीकर्तव्यम् इति अर्थः। चेत् परनिमित्तमपि अस्माभिः लब्धम्। अधुना साक्षात् सूत्रम् अवगच्छामः। एवम् एचः क्रमात् ऐ औ आय आव एते स्युः कदा अचिपर्य सति। अनेन हरये विष्णवे नायकः पावकः सर्वेषां सूत्राणां तत्र विचारः करिष्यते। उदाहरणं प्रथमम् उदाहरणम् अस्ति हरे प्लस ए। अधुना हरे प्लस ए इत्यत्र रकार उत्तर एकारः अस्ति। अयम् एकारः एच् मध्ये अस्ति वा? अस्ति। प्रथमः एव तत्र अस्ति एव ए। अस्तु। ततः परे यः एकारः विद्यते सः अच् मध्ये अस्ति वा? सः अपि अस्ति। इति कृत्वा अस्य एकारस्य स्थाने क्रमेण अय औ आय आव इति भविष्यन्ति। तत् क्रमेण पदं कथम् आगच्छति तस्य कृते अग्रिमं सूत्रं वस्तुतः। क्रमात् इति पदं सूत्रे केन आधारेण स्थापितम् इति कृत्वा तत्र अग्रिमं सूत्रं वर्तते। अस्तु। समस्या एवम् आसीत्। सूत्रे एच स्थाने अय औ आय आव एते आदेशरूपेण आदिष्टाः कथिताः। तत्र एकारस्य स्थाने नाम हरे इत्यत्र विद्यमानः यः एकारः तस्य स्थानेन आदेशरूपेण अय इति कर्तव्यः उत आय कर्तव्यः। एकारस्य स्थाने अय एव कथं किमर्थं क्रियते, आय इति किमर्थं न क्रियते इति समस्या इति प्रश्नः। अस्तु। तेषां कृते उत्तरमस्ति यत्र यत्र स्थानेन्तरतमः इति सूत्रेण निर्देशः न क्रियते, नाम निर्णयः न क्रियते। स्थानेन्तरतमः इति सूत्रं यदा निर्णेतुम् अशक्तं भवति तदा यथासङ्ख्यमनुदेशः समानाम् इति सूत्रं तत्र आगच्छति। तत् सूत्रं किं वदति? यदा यदा समसम्बन्धी विधि वर्तते तदा तदा आदेशाः क्रमेण कुर्वन्तु इति। चेत् अधुना किं भविष्यति? एकारस्य स्थाने क्रमेण यदि पश्यामः चेत् अय इति आदेशः भवति। अय इति भवति चेत् हर् प्लस अकारः तत्र गच्छति, हर यकारः अवशिष्टः तत्र एकारः गमिष्यति, हरये इति रूपम् अनेन साध्यते। तथैव अवगच्छन्तु। पश्यन्तु अत्र विष्णो प्लस ए इति वर्तते। विष्णु अत्र तत्र एकं निमिषम् अत्र विष्णु इति लिखन्तु, अग्रे ए इति लिखन्तु। ओ इत्यस्य स्थाने पुनः औ कर्तव्यः उत आव कर्तव्यः इति समस्या। तस्य कृते यथासङ्ख्यमनुदेशः समानाम् इति सूत्रेण क्रमेण आदेशः कर्तव्यः इति। चेत् ओकारस्य स्थाने औ भविष्यति। विष्ण ओ ए इति आसीत्, विष्ण औ
ए विष्णवे इति रूपं भविष्यति। तथैव नायकः पावकः इत्यत्र नै प्लस अकः प्रत्ययः भवति। नै प्लस अकः ऐ इत्यस्य स्थाने आय नायकः, औ अधिक अकः औ इत्यस्य स्थाने आव् इति क्रमेण आदेशः भवति। एतावता स्पष्टम्? अधुना अग्रिमं ए सूत्रम्। म्हणजे काय? हा? ए म्हणजे काय? ए स्वरः, हा स्वर आहे ना. म्हणजे अर्थ ते का ना ना समजलं नाही मला. जसं जसं मधुवरीचा अर्थ आहे की मधूचा अच्छा, शत्रू. हरयेचा अर्थ मधू काय असं म्हणायचं का तुम्हाला? हा हा हरीचा हरये, अर्थ माहितीये मला. हरये वस्तुतः यदा यदा विभक्ति रूपं नाम सुबन्तं रूपं साधनीयं तदा तदा हरि ओम् किं जायमानं वर्तते न जाने। हाँ, मया एवम् उक्तं यदा यदा तत्र सुबन्तं पदं साधनीयं तदा विभक्तिप्रत्ययानाम् उपयोगः क्रियते। उदाहरणं किम् आसीत्? हरे प्लस ए, वस्तुतः हरि इति प्रातिपदिकं मूलशब्दः। तत्र चतुर्थी विभक्तेः बहुवचनस्य प्रत्ययः वर्तते, एकवचनस्य प्रत्ययः वर्तते ङे। ङे इत्यत्र ङ इत्यस्य इत् संज्ञा भवति, केवल ए इति अवशिष्यते। ए अस्तु, तत्र हरि प्लस ए इति आसीत्, तत्र केनचित् सूत्रेण गुणः भवति, हरे इति रूपं भवति। पुनः हरे प्लस एकारः हरये इति रूपम् अनेन साध्यते। हरे इत्यस्य अर्थः वर्तते हरि के लिए, फॉर हरि। चतुर्थी विभक्त्यन्तम् इदं रूपं वस्तु। नमस्ते। पुनः अधुना न जाने किम् अभूत्, पुनः पुनः सा समस्या जायमाना वर्तते। श्रूयते वा? हरि ओम्। आम् आम् पुनः सर्वे स्टक जाताः, नेटवर्क समस्या अस्ति इति मन्ये। अस्तु, अग्रिमं हेलो, पश्यामः यदि कार्यं करोति चेत् उचितम्। अधुना यदि न भवति पुनः चेत् उचितम्, अथवा त्यजामः अद्य। शुभः पुनः अयं विषयं पठामः, इदं विषयं पठामः। चलति महोदय, चलति। अस्तु, अग्रिमं सूत्रं प्रति गच्छामः। वान्तोयि प्रत्यये इति सूत्रम्। पुनः वान्तः इति प्रथमान्तं पदम्, इ इति सप्तम्यन्तं पदं, प्रत्यय इति सप्तम्यन्तं पदं। यकार आदौ यस्य वर्तते तादृशः प्रत्यय यदि अग्रे वर्तते, निमित्तं किम् अस्मिन् सूत्रे चेत् इ प्रत्यये, इ प्रत्यये परे सति वान्त आदेशः भवेत्। वान्त नाम किम्? औ आव् इति आदेशरूपेण भवन्ति। केषां स्थाने इति कृत्वा ओत् औत् नाम किम्? ओ तथा औ, अनयोः स्थाने औ आव् इति आदेशरूपेण विधीयन्ते। कदा? इ प्रत्यये परे सति, नाम यकारादि प्रत्ययः अस्ति चेत्। निमित्तमपि प्राप्तं, स्थानी अपि प्राप्ता, तथा आदेशाः अपि प्राप्ताः। उदाहरणं पुनः सूत्रार्थं पश्यामः। यकार आदौ यस्य वर्तते तादृशः प्रत्ययः, सः प्रत्ययः परे सति, कस्य परे सति? ओ तथा औ, अनयोः परे सति। कदाचित् ओकारस्य परे यदि यकारादि प्रत्ययः वर्तते, तथा औ इत्यस्य परे यदि यकारादि प्रत्ययः वर्तते चेत् क्रमेण ओ इत्यस्य स्थाने औ, औ इत्यस्य स्थाने आव्, एतौ
आदेशौ स्तः। उदाहरणं किं? गो प्लस् यत् इति प्रत्ययः अस्ति, तस्य गो इति ओकारान्तं पदम् ओ वर्तते, तस्य अग्रे वस्तुतः यत् वर्तते। अत्र अयादि आदेशः न प्राप्यते। किमर्थं न प्राप्यते? वस्तुतः अयादि आदेशे किम् उच्यते? एचः क्रमात् अय औ आय आव् एते स्युः कदा? अचि। अचि इति उक्तत्वात् अत्र तु अच् नास्ति, स्वरः नास्ति इति कृत्वा तत्र अयादि न प्राप्नोति। किन्तु यदि अल्टिमेट् फॉर्म यदि पश्यामः चेत् तत्र गव्यम् इति दृश्यते। तत् कथञ्चित् साधनीयम् इति कृत्वा पाणिनिना इदं सूत्रं रचितं वान्तोयि प्रत्यये। यदा यदा यकारादि प्रत्यय परे वर्तते तदा तदा विद्यमानस्य ओकारस्य तथा औ इत्यस्य स्थाने क्रमेण औ तथा आव् एतौ आदेशौ स्तः। अत्र तु ओकारः अस्ति इति कृत्वा क्रमेण औ इति आदेशः भवति। एवमेव नौ नौ औ इत्यत्र नौ प्लस् यत् इति प्रत्यये तत्रापि क्रमेण यदि पश्यामः चेत् आव् इति भवति। गव्यं नाव्यम् इति उदाहरणद्वयम्। अस्तु, अत्र वार्तिककाराः पुनः किञ्चित् ऐड् कुर्वन्ति, तद्विषये अपि वदामि। अत्र नाव्यम् इति वक्तुं शक्यते, अथवा अग्रिमम् उदाहरणम् अनेन साधयामि। युतिः। अत्र किं भवति? अध्वपरिमाणे च, तत्र एव सूत्रे अग्रिमं पदं वर्तते अध्वपरिमाणे च। वस्तुतः अत्र आदेशः अव आदेशः भविष्यति वा वान्तोयि प्रत्यये इति सूत्रेण इति चेत् न। कस्मात्? यतोहि अत्र यकारः अस्ति किन्तु युतिः इति शब्दः अस्ति, प्रत्ययः नास्ति। प्रत्ययः नास्ति इति कृत्वा इदं सूत्रम् अत्र कार्यं न कर्तुं शक्नोति। कार्यं न करोति इति कृत्वा वार्तिककारैः इदं वार्तिकं रचितं। वार्तिककाराः वदन्ति अध्वपरिमाणे इत्यस्मिन् अर्थे यदि कश्चन यकारादि शब्दः आयाति चेत् ओ इत्यस्य स्थाने अव् इति आदेशः भविष्यति इति अर्थः। एतद् अवगतं वा? हरि ओम्। Yes, Haji. वेदः कः तद् वदामि। अत्र अस्मिन् सूत्रे इ प्रत्यये इति उक्तं। प्रत्यये इति उक्तम् इति कृत्वा अत्र यत् इति प्रत्ययः अस्ति। नाव्यम् इत्यत्रापि यत् प्रत्ययः वर्तते, किन्तु अस्मिन् उदाहरणे युति अयं प्रत्ययः नास्ति। प्रत्ययः नास्ति इति कृत्वा वान्तोयि प्रत्यये इदं सूत्रं तत्र कार्यं न करोति चेत् कथं रूपं साधनीयं गव्युतिः इति चेत् तत्र वार्तिककाराः वदन्ति तत्र युति इति शब्दः यदा परिमाणवाचक नाम अध्व नाम मार्ग, परिमाण मतलब नापना, जैसे कि किलोमीटर, ऐसा यदि कुछ किलोमीटर के हिसाब से कोई शब्द आया हो तो उस शब्द के साथ भी अव आदेश होगा, ऐसा अर्थ। तो इसका गव्युति बनेगा ग ओकारस्य स्थाने अव युतिः इति शब्देन सह गव्युतिः इति रूपम् अनेन साध्यते। इदं स्पष्टं नास्ति चेत् श्वः पुनः पश्यामः। I hope it is clear. So I have a quick question. So here we are using the word pratyaya to mean pratyaya suffix. पुनः वदतु एकवारं। So we are saying the word pratyaya over here. That over here means pratyaya suffix. Suffix. Here it means suffix. Correct.
Thank you. So this difference, I will explain if it is not clear. What is there? What happened? Yacho yavayavah says if there is a ach, if there is a nimitta ach. Vantoi pratyay says if there is a yakara pratyay suffix. Then adva parimane adds if there is a particular word which starts with ya but which has the meaning of adva parimana. मार्ग, अध्व मतलब मार्ग, परिमाण मतलब नापना. तो मार्गवाचक, मार्ग का परिमाणवाचक यदि कोई शब्द है, उस शब्द के साथ भी अव आदेश होगा. उस शब्द के योग में पूर्व वाले ओकार को अव आदेश होगा, ऐसा अर्थ है. इतना ही था अयादि आदेश का. फिर से देखेंगे कल. अत्र समापयामः. तत्र नेटवर्क समस्या आसीत्, क्षम्यतां तस्य कृते. पश्यामः श्वः. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शांति शांति शांतिः. हरिः ओम. श्री गुरुभ्यो नमः. हरिः ओम. हरिः ओम.